यस्य ज्ञानदया सिन्धो रगाधस्य नघा गुणाः सेव्यतामक्षयो धीरा सश्रियै चामृताय च। सर्वेभ्यः राम राम राम। कृपया क्षम्यताम्, अद्य इंटरनेट कनेक्शन सम्यक् नास्ति, तथापि प्रविष्टवान् अहं। पश्यामः भगवान् कथम् अनुकूलं करोति इति। प्रथमं वयं तत्र नाट्यवर्गस्य उच्चारणं कुर्मः। अनन्तरं तत्र नाट्यवर्गस्य एकवारं चाण्टिङ्ग् कुर्मः। तदनन्तरं नाट्यवर्गस्य विषये अभ्यासः निर्मितः, तस्य अभ्यासं कुर्मः। अद्य श्वः च नाट्यवर्गविषये वयं पश्यामः। एतद् अस्माभिः पूर्वम् अधीतं, तथापि इदानीं पुनरावर्तनं क्रियते। अस्तु। So we are revising, though we have studied the Natya Varga. So we are going to revise the Natya Varga chanting, and then we are going to see the exercises. This is the agenda for today and tomorrow. Bhagavad Sankalpa, how he takes us, let us see. So Daksha. So Daksha. Namaskar Mahodaya. Can you chant? Start. अस्तु। अथ नाट्यवर्गः न्यषादर्शभगान्धार षड्जमध्यमधैवताः पञ्चमश्चेत्यमी सप्ततन्त्री कण्ठोत्थिता स्वराः षड्जं मयूरो वदति गावस्त्रिषभभाषिणः अजाविकन्तु गान्धारं क्रौञ्चः क्वणति मध्यमम् पुष्पसाधारणे काले पिकः कूजति पञ्चमम् धैवतं हेषते वाजी निषादं बृंहते गजः मयूरादय एते पत्ता गायन्ति पञ्चमम् काकली तु कले सूक्ष्मे ध्वनौ तु मधुरा स्फुटे कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु ऋणामुरसि मध्यस्थो द्वाविंशतिविधो ध्वनिः समन्द्रः कण्ठमध्यस्थस्था तारश्शिरसि गीयते समन्वितलयस्त्वेकतालो वीणा तु वल्लकी विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी ततं वीणादिकं वाद्यमानद्धं मुरजादिकं वंशादिकं तु शिशिरं कांस्यतालाधिकं घनं चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं मृदङ्गामुरजाभेदास्त्वङ्क्या लिङ्ग्योर्ध्वकास्त्रयः त्याद्यशः पटहो ढक्का भेदी स्त्री दुन्दुभिः पुमान् आनकः पटहो स्त्री स्यात् कोनो वीणादिवादनम् वीणादण्डः प्रबालः स्यात् ककुभस्तु प्रसेवकः कोलम्बकस्तु कायोऽस्या उपनाहो निबन्धनम् वाद्यप्रभेदा डमरुमड्डुडिण्डिमझर्झराः मर्दलः पणवोऽन्ये च नर्तकीलासिके समे विलम्बितं धृतं मध्यं तत्त्वमोघो घनं क्रमात् तालः कालक्रियामानं लयः साम्यमथा स्त्रियां ताण्डवं नटनं नाट्यं लास्यं नृत्यं च नर्तने तौर्यत्रिकं नृत्यगीतवाद्यं नाट्यमिदं त्रयम् भ्रकुंशश्च नर्तकः श्रीवेषधारी पुरुषो नाट्योक्तौ गणिकाज्जुका भगिनीपतिरावुत्तो भावो विद्वानथावुकः जनको युवराजस्तु कुमारो भद्रतारकः देवी कृताभिषेकायाम् इतरा राजा भट्टारको देवस्तत्सुता क्षम्यतां राजा भट्टारको देवस्तत्सुता भद्रदारिका देवी कृताभिषेकायाम् इतरासु तु भट्टिनी अब्रह्मण्यमवध्योक्तौ राजस्यादस्तु राष्ट्रियः अम्बा माताथ बाला स्याद्वासूरार्यस्तु मारुषः अत्तिका भगिनी ज्येष्ठा निष्ठा निर्वहणे समे हण्डे हञ्जे हलाह्वाने नीचां चेटीं सखीं प्रति अङ्गहारोऽङ्गरिक्ष्वेपो व्यञ्जकाभिनयौ समौ
निवृत्ते त्वङ्गसत्त्वाभ्यां द्वे त्रिष्वाङ्गिकसात्विके शृङ्गारवीरकरुणाद्भुतहास्य भयानकाः बीभत्सरौद्रौ चरसाः बीभत्सरौद्रौ चरसाः शृङ्गारश्च चिरुज्ज्वलः उत्साहवर्धनो वीरः कारुण्यं करुणाघृणा कृपादयानुकम्पा स्यादनुक्रोशोऽप्यथोहसः हासो हास्यं च बीभत्सं विकृतं त्रिष्विधं द्वयं विस्मयोद्भुतमाश्चर्यं चित्रमप्यथ भैरवं दारुणं भीषणं भीष्मं घोरं भीमं भयानकं भयङ्करं प्रतिभयं रौद्रं तूग्रममीतृषु चतुर्दशतरस्त्रासो भीतिर्भिः साध्वसंभयं विकारो मानसो भावो नुभावो भावबोधकः गर्वोऽभिमानोऽहङ्कारो मानश्चित्तसमुन्नतिः दर्पो वलेको वष्टम्भश्चित्तोद्रे कस्मयो मदः अनादरः परिभवः परिभावस्त्रियस्क्रिया रीढावमाननावज्ञा वहेलनमसूक्षणं मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जा सापत्रपान्यतः क्षान्तिस्तितिक्षाभिध्यातु परस्य विषये स्पृहा अक्षान्तितीर्ष्याश्चूयातु दोषारोपो गुणेष्वपि वैरं विरोधो विद्वेषो मन्युशोको तु सुस्त्रियां पश्चात्तापोऽनुतापश्च विप्रतीसार इत्यपि कोपक्रोधामर्हरोषप्रतिघारुत्कृधौ स्त्रियौ शुचौ तु चरिते शीलमुन्मादश्चित्तविभ्रमः प्रेमानाप्रियताहार्दं प्रेम स्नेहोधदोहदम् इच्छाकाङ्क्षा स्पृहेहादृट् वाञ्छालिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोत्यर्थं लालसाद्वयोः उपाधिर्ना धर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानमुत्कण्ठोत्कलिके समे उत्साहोऽध्यवसाय स्याद् सवीर्यमतिशक्तिभाक् कपटोस्त्रिव्याजदम्भोपधश्चत्मकैतवे कुसुतिर्निकृतिशाठ्यं प्रमादो नवधानता कौतूहलं कौतुकं च कुतुकं च कुतूहलम् स्त्रीणां विलासबिब्बोक विभ्रमा ललितं तथा हेलालीलेत्यमीहावाः क्रिया शृङ्गारभावजाः द्रवकेलिपरिहासाः क्रीडा लीला च नर्म च व्याजोपदेशो लक्ष्यं च क्रीडा खेला च कूर्दनम् घर्मो निदाघस्वेदस्यात् प्रलयो नष्टचेष्टता अवहिताकारगुप्तिः समो संवेगसम्भ्रमो स्यादाच्छ्रितकंहासः सोत्प्रासः समनाक्स्मितं मध्यमस्याद्विहसितं रोमाञ्चो रोमहर्षणं क्रन्दितं मृदितं कृष्णं जृम्भस्तुतिजृम्भणं विप्रलम्भो विसंवादो रिङ्गणं स्खलनं समे स्यान्निद्राशयनं स्वापः स्वप्नः संवेश इत्यपि तन्द्री प्रमीला भ्रुकुटिर्भ्रूकुटिस्त्रियाम् स्यादसौम्येक्ष्णि संसिद्धिप्रकृतित्विने स्वरूपं च स्वभावश्च निसर्गश्चाथवे पथुः कम्पोत्थक्षण उद्धर्षो महा उद्धव उत्सवः इति नाट्यवर्गः। उत्तमरीत्या उक्तवती. We'll go for the exercises. धन्यवादाः. This is exercise number 6, Natyavarga.
So let me make this slightly bigger. First question, Saptaswaraha ke. Saptaswaraha ke. Others also can answer. Only the regular students need not answer. Akhila, okay. Akhila Bagini. Namaste Mahodaya. Putri vadati. Saptaswaraha ke. निषादर्शभ षड्ज मध्यमधैवताः पञ्चमश्चेत्यमी सप्ततन्त्री कण्ठोत्थिता स्वराः. Saptaswaraha. स्वराः इति सन्ति. षड्जं ऋषभं षड्जं ऋषभं गान्धारं मध्यमं पञ्चमं दैवतं निषादम्. Okay. So these are the Saptaswaras. Now, so in the Nishada, Shaddam, Rishabham, probably in Tamil we will tell like that. But in Sanskritam we say Nishadaha, Shadjaha, Nishadaha, Rishabhaha. Anamari, can you tell like that? Nishadaha. Nishadaha. In the order. Let her only tell. Nishadaha. Mahodaya, Shadjaha, Rishabha, Tadrishama, Nishadaha. Pankti. Nishada, the Pankti Anusara. Pankti Anusara. Idappadi solma, Nishadaha, Rishabha. Nishadaha, Rishabhaha, Gandharaha, Shadjaha, Madhyamaha, Daivataha, Panchamaha. Ete Saptaswaraha. Very good. Very good answer. Chaturvidha Vadyaha ke. Can you answer that? Matavadati. Matavadati. Mridanga Muraja. Chaturvidha Vadyaha ke. Chaturvidha Mridanga Muraja Tadva Mode Samshaya Asti. Na, Tad Nasti. Tat specific instruments Asti. Veena. This is another. Veena Muraja. This is also not the answer. Okay. Let me come back to you. Ekanisham, Amagachami. Radhika Mata. Tatam. Tatam iti Veenadi Vadyam Tatam. Anadham Murajadi Vadyam. Sushiram Vamshadi Vadyam. And Ghanam Kamsya Taladi Vadyam. Iti Chaturvidha Vadyaha. So, what are the four types actually? Tatam is one type. Tatam is like stringed instruments or yes. We will come to the explanation. You just tell me the four names. Tatam, Anadham, Sushiram, and Ghanam. Yes. Tatamam etadvartade. Tatam, Anadham, Sushiram, Ghanam. Yete Chaturvidha Vadya. Now you can explain. Tatam, what is Tatam? Tatam is Veenadi Vadyam, stringed instruments. Next step. Then Anadham is Murajadi percussion instruments. Percussion instruments are this you are having mridanga and others, no? So mridanga like leather with leather or animal skin like that. Animal skin, hide based. Yes, animal hide. Next step. Then Sushiram is Vamshadi Vadyam, that is something like a flute, air, wind instruments.
Okay, very good. Next. And Ghanam is the talam like our jalra we have, no? Like that. Kamsadi made of metal for Metal based. metal instruments. Very good answer. So etad chaturvida vadyaah. Okay. What is this? Nartakah Vidyarabhya Sakhi Paryantam Nataka Patrani Amarakosh. Okay, this question we will take it out. Okay. Fourth question. Amarakoshe Vidyamana Rasaha Ke. So which are the rasas in Amarakosha? Do you want to answer that also? Navarasaha Navarasaha Bharatena Uttam. Amarakoshe Kati Rasaha Santi. They are not the one which is mentioned in this Natyavarga? Not this one? Can you please come to that line, Navarasa line in Amarakosha, and count the rasas which are mentioned? Shringara, Veera, Karuna, Adbhuta, Hasya, Bhayanaka, Bibhatsa, Raudra, Shringara. Shringara is over. Then, yes, so only Shringara, eight Amarakoshena Ashtau Rasaha. First we started, yes, we started with Shringara. So only 8 rasas mentioned by Amarasimha. Which is the rasa left out? Shantarasa. Shantarasa is left out. So Shantarasa is left out. So Amarakoshe Vidyamana Rasaha Kati, if the question is asked, Nava is the answer. Ashta is the answer. Amarakoshe, Ashta is the answer. Te ke itukte, you have already mentioned all the names. Next, Sprihayaha Kati Namani Uttani Likata. Spriha. Could you locate that, Spriha? Yeah, Spriha is Prema. That one. Prema na priyata hardam prema sneho dohadam. How many names for Spriha? Prema priyata hardam. And Sneha, that's all, I think. Ichha Kanksha Spriha. Ichha Kanksha Spriheha. So how many Sprihayaha Kati Namani Uttani? I think from Dohadam it's 12. From Dohadam it starts. 12. From Dohadam. 12. Dohadam, Ichha, Kanksha, Spriha, Iha, Trid, Vancha, Lipsa, Manorathaha, Kamaha, Abhilashaha, Tarshaha. Very good. Uttama. 12 names and these are the names. Okay. Now, Dhanyavada Bhagini. I will reach out to you again. Samuha Itara Padam Pratak Kuruta. Separate the odd word one out. Parankusha Nambi. Do you want to answer that? Bhavan Uttaram Datum Ichchati va? Veena Mridanga Dhakka Dundubi. Veena. Kimartham tatha asti? Can you reason out? Mridanga Muraja Bhera
वंश्यालिङ्ग्योनि सकाश्रयः शाद्यशपटहो ढक्का बेणी स्त्री दुन्दुभिः पुमान् So परन्तु veena is what? Veena is what type of instrument? समन्वितलयत्वे कतालोभि That I understood. Why did you take out veena from that list? भवान् आङ्ग्लभाषां जानाति वा? मया तत्र संस्कृतेन वक्तव्यं वा तमिळ् भाषया वक्तव्यं वा किम्? तमिळ् भाषा तमिळ் भाषा. வீணா மிருதங்க டக்கா துந்துபி அதுல வீணாவை நீ வெளியில எடுத்த எதனால? வாட் இஸ் த ரீசன்? எதனால வெளியில எடுத்த அத சொல்லணும் நீ. Veena string instrument. Veena is the string instrument. Mridanga, dhakka, dundubi are what kind of instrument? Anadham. Vadyam, percussion instruments, and they are anadham. As per Amarat Sinha, they are what kind of instrument are there? Anadham Murajadika. So Anadham. Now we get into next one. Veena, Vipanchi, Vallaki, Parivadini. परिवादिनी. Why? किमर्थम? Reason? वीणा विपंची वल्लकी एतानि नामानि वीणायाः. वीणायाः. परिवादिनी इति परिवादिनी इति कस्याः नाम? न जानामि. परिवादिनी इत्युक्ते विशेषवीणा सितार इति कथयन्ति किल तत्र आङ्ग्लभाषायां. सप्त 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 सप्ततन्त्रयः सप्ततन्त्रयः यत्र सन्ति तादृशवीणा परिवादिनी इति उच्यते. परिवादिनी is a special veena which has 7 strings. So it is a special veena, whereas veena, vipanchi and vallaki are a ordinary veena which are normal veena. Okay, so parivadini, the answer is correct. Next, abhimanah, avamanana, paribhavah, rida. अभिमानः. Hard word. Abhimana. So abhimana is what? Abhimana is मर्यादा. Abhimana as per Amarakosha is garvo, bhimano, hankaro. So is ahankara, whereas avamanana, paribhava and rida are parasya vishaye insult. But insult, anadaraha. Parasya anadaraha. Next question. Kapataha, kaitavam, kusrutihi, kautukam. Which is the odd word out? कपटः. किमर्थम? कपटं नाम शाठ्यं. शाठ्यं. सम्यक्. तर्हि अन्यस्य नाम?
So kapato strivyaja dambo padayashchadmakkaitave kusmritirnikritishatyam. So if you see here, kapataha, vyajaha, dambaha, upadihi, छद्म कैतवम कुसृति निकृति शाठ्यम एते नव नामानि शाठ्यस्य परन्तु कौतुकम् इति नाम कस्य कौतुकम् इति भिन्नं कुतूहलं कौतुकं तु कुतूहलं that is a भिन्न that is different next line it is so kutukalam or kautukam should be out odd word out here okay next last question विस्मयः अद्भुतः आश्चर्यः चित्रः विस्मयः अद्भुतः आश्चर्यः एते आश्चर्यः चित्रम् इत्युक्ते चित्रः इत्युक्ते किम् ड्राइंग न श्रूयते न श्रुतं चित्रमप्यतद्भैरवं निर्क्याद अदंत चित्रम एन्न ड्राइंग चित्रकरण ड्राइंग नास्ति तद् अन्यस्मिन् कांटेक्स्ट मध्ये तद् भवितुमर्हति अत्र तु तथा नास्ति See, adbhutaha, ascharyaha, chitraha are there, no? They are visheshanignas, which means adbhutaha, adbhuta, adbhutam, adbhutaha purushaha, adbhuta nari, adbhutam kulam iti agacchati. Visheshanignaha, ascharyaha, ascharya, ascharya, chitraha, chitra, chitram iti tatra visheshanignaha. परन्तु विस्मयः इति तत् सः विशेषनिग्नः नास्ति विशेषणम् अनुसृत्य विशेष्यम् अनुसृत्य विशेषणस्य लिङ्गपरिवर्तनं भवति ये विशेष्यम् अनुसरन्ति ते विशेष्यनिघ्नाः एवं अस्तु धन्यवादाः पराङ्कुश महोदय यू हैव आंसर्ड वेरी वेल अतीव उत्तम प्रयत्नः भवतः साधु प्रयत्नः श्लाघनीयः प्रयत्नः धन्यवादाः we will continue the class and exercises tomorrow request all of you to read the Natya Varga and come we will discuss tomorrow धन्यवादाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु धन्यवादाः।